वन्दे सूत्रपति जयातः जनं वैवस्वदाशामको वामाग्नेयो यस्मात् जजामहे त्वा विश्वे ददात्वं महितो न सम्भो वैराजन्ते सुसन्निधत्ता वैश्यामतीसो विपदानामनाभिर्यामे सस्तां दनितां दधातु आयातु भगवान् दिव्योदान्तस्यान्तो जनप्रियः वरिष्ठ सर्वभक्तानां सर्वदा दनदो वरः सूत्रपति जयातः योगितः परं सह देवताभिर्नमन्यता यस्तु धर्मरथो नित्यं ऋषभिश्चानुगामिनं शान्तं भगवन्तं वो ॐ विश्वक्सेनमावाहयामि ॐ शान्तमावाहयामि ॐ अमितमावाहयामि ॐ विद्यानपायनमावाहयामि तद्दक्षिणे सूत्रवतीमावाहयामि जयामावाहयामि इति भूत्ये समावाह ॐ हं ॐ यं ॐ रं ॐ वं सूत्रपतिर्याधेत श्री विश्वक्षेणाय नमः पुष्पेण आसनं परिकल्पयामि रामदेशोपदानमनाधर्यामे हस्ताञ्जलितान् ददातु सूत्रवतीर्याधेत श्री विश्वक्सेनाय नमः समर्पयामि प्रार्थनान् समर्पयामि आग्नेयो यस्मात् जजामहे त्वा विश्वे ददात्वं महितो न सम्भो वैराजन्ते सुसन्निधत्ता सूत्रवतीर्याधेत श्री विश्वक्सेनाय नमः घोरकस्नानं समर्पयामि प्लोतेन विमृजामि ॐ सू ॐ जम् अक्षरस्सु यो गन्धो गन्धर्वेषु च यज्ञशः दैवो यो मानुषो गन्धः समागन्धः सुरभिर्जुषदा विश्वक्सेनाय नमः दिव्यपरिमलचन्दनं समर्पयामि तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ विश्वक्षेणाय नमः शान्ताय नमः ॐ हराय नमः अमिताय नमः ॐ नित्यानपायिने नमः ॐ सूत्रवत्यै नमः ॐ जयायै नमः सूत्रवती जया सहित श्री विश्वक्सेनाय नमः पुण्य पुष्पाणि समर्पयामि अग्निन्दोतं वृणीमहे होतारं विश्ववेदसा यज्ञस्य सुकृतम् सूत्रपति जयासहित श्री विश्वक्षेणाय नमः परिमल धूपमाग्रापयामि दीपं दर्शयामि प्रथमजातस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो माततातु सैदेवमावाह अर्घ्यं समर्पयामि आचमनं समर्पयामि अग्नायाहि वेतये गृणानो हव्यदातये निहोतादस्सि बर्हिषि जयासहित श्री विश्वक्षेणाय नमः कैङ्कर्य साफल्यार्थं सर्वशान्त्यर्थं काश्मीरफल दाडिमी फलान् निवेदयामि ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ नमो विष्णवे एते शतम्बरुनय सहस्रं जग्नियाप्पाशाविदधा पुरुत्रा तेभ्यो न इन्द्रस्य पितोत विष्णुर्विश्वे देवा अमञ्जन्तु मरुदस्वस्य आनीयं समर्पयामि आचमनं समर्पयामि तर्जनीहस्तमुद्राय मङ्गलं शान्तमूर्तये सर्वविघ्नविनाशाय विश्वक्षेणाय मङ्गलम् सूत्रवती जया सहित श्री विश्वक्सेनाय नमः दिव्यमङ्गलनीराजनं दर्शयामि लक्ष्मीरमण गोविन्द गोविन्द लक्ष्मीरमण गोविन्द विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि अन्नस्यान्त प्रचोदयात् पुष्पाञ्जलिं समर्पयामि सुरासुरशिरो रत्नमरीचिगजदाङ्ग्रजे विज्ञान्तकार सूर्याय विश्वक्षेणाय ते नमः विश्वक्सेन हरेर्भक्तपूजायां हीनमेव यतु नमस्ते विदोत्पादो प्रणामं कारयेत् पुनः ध्यान आवाहनादि सर्वोपचार पूजया भगवान् सर्वात्मकः विश्वक्सेनः सुप्रीतः सुप्रसन्नः सुवरदो भवतु विश्वक्सेनस्य प्रसादं स्वामिनः पादुकयो निक्षिपेत् लोकाः समस्ताः सुखिनो भवन्तु यजमानस्य शिरसा गृह्णाति वनमालीकतीशाङ्गी शङ्की चक्रे जनन्दके श्रीनारायण विष्णुर्वासुदेवो विरक्षतु विष्णुस्त्वां रक्षतु चक्रवोर्ध्वं दनः पूर्वगुं शीर्नन्दगोधस्तात् वासुगिरन्तरेष्वितरेस्त्रा विघ्नादेशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वरुणो विक्रमा कुबेरार्दक्षयात् श्री
सर्वाभ्यवूनाभ्य सम्यक् सुमनसः सर्वे रक्षन्तु श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यः ओम विश्वक्सेनाय नमः सुप्रीतः सुप्रसन्नः सुवरदो भवतु यज्ञेन यज्ञमय दन्त देवा तानि धर्माणि प्रथमान्यासन्नागं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः विश्वक्सेनं यथाशुकमिधास्थानमुद्वाशयामि शोभनार्थं क्षेमाय पुनः गमनाय च धारासु सप्तस्सु च मानशेषु सरत्सरित्सु परिपूरितेषु अपोमि गृह्णं प्रतिपादयिष्ये कृणोमि दत्तागुं सुचरगुं सुशर्मा शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा भूता भूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः भूता ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुवादोद्भवं शुद्धं सर्वमङ्गलदायिना ब्रह्मणा स्मृतं यज्ञा मन्त्रभूतं शुभावहं कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याताः पञ्चगङ्गा प्रकीर्तिताः छिन्दे एतत्कर्म विघातिनः समर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मसु क्षराजसमुद्भूता शाखायाः पल्लवध्वजः युष्मान् कुम्भे अर्पयामि सर्वदोषापनुत्तये नारिकेलसमुद्भूता त्रिनेत्रहरसंहता दुरितं सर्वं पापं पीडाञ्च मे नुदा रत्नानि दाशुषे सुवानि सहिता भगः भागं चित्रमीमहे हरके पाञ्चभूतिकमावाहयामि आधारे पृथिवीमावाहयामि पार्श्वयोः अग्निमावाहयामि अग्निमावाहयामि कुक्षौ आकाशमावाहयामि अन्तरिक्षमावाहयामि कण्ठे रुद्रमावाहयामि विष्णुमावाहयामि जले सर्वतीर्थजनावाहयामि शतं वरुणय सहस्रं यज्ञियाः पाशाविदधा पुरुत्रा तेभ्यो न इन्द्रस्य विदोत विष्णुर्विश्वे देवा मुञ्चन्तु मरुतस्वस्य ॐ वरुणमावाहयामि समावाहयामि रक्ताम्बरधरमावाहयामि याजुष्पतिमावाहयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः आसनः परिकल्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः समर्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः समर्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः आचमनीयं समर्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः क्षणमन्त्रस्नानं समर्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः लोकवस्त्रण्यावरणाद्यलङ्करणार्थं पुष्पाक्षदादीन् समर्पयामि ॐ वरुणाय नमः ॐ प्रचेदसाय नमः ॐ रक्ताम्बरधराय नमः ॐ ज्ञानस्पतये नमः गङ्गादि सर्वतीर्थजलाय वरुणाय नमः नानाविधपरिमलपत्रपुष्पाक्षतपूजान् समर्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः माग्रापयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः दीपं दर्शयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि गङ्गादि सर्वतीर्थजलाय वरुणाय नमः नारिकेलनिवेदनं समर्पयामि ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ नमो विष्णवे नमः गङ्गादि सर्वतीर्थजलाय वरुणाय नमः पानीयं समर्पयामि आचमनं समर्पयामि ताम्बूलं समर्पयामि नीलाचलनिवासाय नित्याय परमात्मने प्राणनादाय जगन्नाथाय मङ्गलम् वेद वेदान्त वेद्याय याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् नृसिंह गोविन्द गोविन्द सुधीश्वरा
वरुणाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् सर्वतीर्थजलाय वरुणाय नमः सर्वोपचाराणि समर्पयामि ओम भूः भवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापोत्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरोम् अद्य पूर्वोक्त एवं गुणविशेषण विशिष्टायाम् अस्यां शुभजितौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य अगणितानेक दिव्यावतारस्य आदिमध्यान्तरहितस्य परव्यूह विभव अन्तर्यामि अर्चास्वरूपस्य विष्णुपुरुष सत्य अच्युत अनिरुद्ध नामधेयस्य अखिल हेय प्रत्यनीक कल्याण गुणाकरस्य अवाप्त समस्त कामस्य निखिल जगदुद्भव स्थिति संहार कारणस्य सर्वकैंकर्यानुरक्त भुजगढयनशायिनः सर्वज्ञस्य सर्वशक्तेः सर्वनियामकस्य श्री भूनीराकर कमल संवाक्यमान चरण नलिनयुगलस्य श्री वैखानस प्रशंसमान पंचविध व्यूहात्मकस्य साधुजन प्रार्थना सार्थकीकरण चरण वैभवोत्पादितस्य सेव्यमान मुनिजन हृदयारविंद निवासरतिकस्य सकल चराचर दुरित प्रशमन स्वश्रेयस सुलभ परार्चावतारधारिणः परमपुरुषस्य भगवत श्रीमन्नारायणस्य श्रीमंगलाद्रिवासस्य प्रह्लादवरदस्य श्रीलक्ष्मी नृसिंहस्वामिनः अनुग्रह प्रसाद सिद्ध्यर्थं सर्वेषां सर्वभक्तजनानां च ईप्सितार्थबल सिद्ध्यर्थं सकल मनोभीष्ट बल सिद्ध्यर्थं सर्वरक्षाकरार्थं स्वामिनः क्रियमाणः सार्वकामिक नवान्निक दीक्षायुत ब्रह्मोत्सवाख्यं कर्म करिष्यमाणः एतत् दिव्य तिरुकल्याण महोत्सवे सुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थं अभ्युदयार्थं च सद्भिर्महाजनैः सह स्वस्ति सुपुण्याः वाचनं करिष्ये शाम्यन्तु घोरानि शाम्यन्तु पापानि शाम्यन्तु ईतयः शाम्यन्तु घोरानि शाम्यन्तु पापानि शाम्यन्तु ईतयः शाम्यन्तु घोरानि शाम्यन्तु पापानि शाम्यन्तु ईतयः अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे विष्णुर्विचक्रमे त्रेधानि ददे पदं पदा विचक्रमे विष्णुर्गोपालाभ्यः कर्माणि धारयन् कर्माणि पश्यत यतो व्रतानि पस्पसे सखा विष्णो परमं पदकं सदा पश्यन्ति सूरयः प्रासो विपन्यवो जागृवागं सस्रमिन्दते विष्णोर्यत्परमं सिञ्जामेदुषा प्रजामायुर्धनं च बृहस्पति प्रसूतो यजमानय हमारिषद शिवो हव्यामरुतः सुतेनागुं सुजगुं हिणाम्यद्धरगुं सुजभ्यः अदेन सत्यमुदसामायन्तु जयन्मानस्तु जय पावका द्रविणसत्तुरस्य द्रविणोदास्तनुरस्य प्रियं द्रविणोदा वीरवतीमिषं नो द्रविणोदारासुते दीर्घमायुः सविता पश्चादात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् स्ववधु सर्वदा सवितानो रासदां दीर्घमायुः नवो नवो भवति जायमानोऽह्नाङ्के दुर्षसामेत्विग्रे भागं देवेभ्यो विददात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः इत्युन्नया पदं दिरविद्योद्भरं धीम्याकाम्यानि जनिष्ठो अभोनर्यस्व जात प्रोर्वसी स्थिरत दीर्घमायुः सञ्जीवस्य रथो वर्धमानस्य दम्हे मन्दाक्षतमुपसन्ता सदमिन्द्राग्नि सविता बृहस्पतिः सदायुषा हविषेमं पुनर्धुः देवा वसवः सौम्याधत्यदश्नो देवीरजराश्रविष्टा परस्ता
हिरण्यचन्द्रुगपान्नपात्सेदो हिरण्यवर्णः हिरण्ययात्पर्योने निषद्या हिरण्यदादजन्नमस्मै ध्यामस्तोमो समयामवाजमानो मन्त्रो शरदेहोपयातो लघोनव्यक्तम् मधुगोष्वन्दरा भूतांसो अस्मिनोक्राममप्रारुषन्त्वा पुनरागा पुनर्नवा सर्वम् तेजक्षुः सर्वमायुष्यते विदम् हर्यमनम् बृहस्पतिमिन्द्रम् दानाय चोदया वाचम् विष्णुगुम् सरस्वतीगुम् सवितारम् च वाजिनम् सोमगुम् राजानम् वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुम् सूर्यम् ब्रह्माणम् च बृहस्पतिम् वरुणा सोमनसंवृप्तम् रायस्कोशम् गजमानेषु दत्तम् प्रजाम् पुष्टिम् भूतिमस्मासु दत्तम् दीर्घायुत्वाय प्रतिरतन्नायुः श्रीर्धातश्रिय आनिर्याय श्रियम् वयोजऋतुभ्यो ददाति श्रियम् वसानामृतत्वमायन् भवन्ति सत्यासमिदामि तद्रो गङ्गोर्यासिनी बालीया राकाया सरस्वती इन्द्राणी मक्वभूतये वरुणानि स्वस्तये हुटाकेरिणामन्यमानो मर्त्यम् मर्त्यो जो हवीमि वेदो यशो अस्मासु देहि प्रजाभिरग्ने अमृतत्वमस्य यस्मै त्वगुम् सुकृते जातवेदमुलोकमग्ने क्लवस्यो नो अश्विनगुम् सपुत्रिणम् वीरवन्तम् गोमन्तकम् रयन्नसते स्वस्ति हर्यप्रजाम् मे गोपायाम् मृतत्वाय जीवसे जाताञ्जनिष्यमाणाम् च अमृते सत्ये प्रतिष्ठिता सुग्रामाणम् पृथिवीन्ध्यामने हतगुम् सुचर्मानमदितिगुम् सुप्रणीतिम् दैवेनावग्धस्वरित्रामनागसहस्रवन्ती मारुहेम स्वस्तये शतायुधाय शतवीर्याय शतोदयेऽभिमादिशाहे यो नः शरदो अजीतानिन्द्रो मे शतति दुरितानि विश्वा दक्षिणा वदामि दिमानि चित्रा दक्षिणा वदान्ति सूर्याः दक्षिणावन्तो अमृतो भजन्ते दक्षिणावन्तः प्रतिरतन्नायुः भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाख्यभिर्यजत्रा शिरैरङ्गैः सुष्ठुवागुम् स्वस्तनोभिर्व्यसेम देवहितम् यदायुः शरदो अन्तिदेवा यत्र नश्चक्राजलसम् तनूना पुत्रासो यत्र पितरो भवन्ति मानो मध्यानीर्षदायुर्गन्तो अन्तरिक्षमतिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् सर्वे देवाः प्रियन्ता प्रियन्ता सर्वे ऋषयः प्रियन्ता प्रियन्ता सर्वे पितरः प्रियन्ता प्रियन्ता सर्वे ग्रहाः प्रियन्ता प्रियन्ता सर्वाः देव्यः प्रियन्ता प्रियन्ता सर्वाः ऋषिपत्न्यः प्रियन्ता प्रियन्ता सर्वाः पितृपत्न्यः प्रियन्ता प्रियन्ता सर्वे वेदाः प्रियन्ता प्रियन्ता सर्वे यज्ञाः प्रियन्ता प्रियन्ता पुण्याहमस्तु अस्तु शिवमस्तु अस्तु आयुष्यमस्तु अस्तु आरोग्यमस्तु अस्तु अविघ्नमस्तु अस्तु अचलमैश्वर्यमस्तु अस्तु यत्पापं तत्प्रतिहतमस्तु अस्तु यत्रेयस्तदस्तु अस्तु शिवं कर्मास्तु अस्तु शिवपक्षोऽस्तु अस्तु शिवा अर्धवस्तन्तु सन्तु शिवानि नक्षत्राणि भवन्तु भवन्तु सर्वकर्म समृद्धिरस्तु अस्तु सर्वधनधान्य सम्पूर्णमस्तु अस्तु यन्नक्षत्रं तद्वत्कुर्वीतो भविष्यम् यदा वै सूर्योदयते नक्षत्रं नयति यावति तत्र सूर्यो गच्छेत् जगन्यं पश्येत् यावति कुर्वीत यत्कार्ये स्यात् एव कुरुते ओम अद्यमया पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्यां शुभजितौ स्वामिनः क्रियमाणः तिरुक्कल्याण महोत्सव कर्मणि ओम पुण्याहं भवन्तो ब्रवन्तु ओम पुण्याहं पुण्यमस्मिन् कर्मणि ओम पुण्याहं भवन्तो ब्रवन्तु ओम पुण्याहं पुण्यमस्मिन् कर्मणि ओम पुण्याहं भवन्तो ब्रवन्तु ओम पुण्याहं ओम स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न बृहस्पतिर्दधातु पूर्वोक्त यजमानाय पूर्वोक्त तेजन कर्मणि ओम स्वस्ति भवन्तो ब्रवन्तु स्वस्ति कर्मणि भोगु स्वस्ति भवन्तो ब्रवन्तु स्वस्ति कर्मणि भोगु स्वस्ति भवन्तो ब्रवन्तु स्वस्ति हव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनाराधान् हविषा वर्धयन्तः
वीरा त्रीणि वै देवानां वृद्धानि चन्दागुं क्षेत्रेण सवनानि लोकामेव तद्वीर्य एषु लोकेषु प्रतिष्ठति पूर्वोक्त एवं विशेषण विशिष्टायाम् अस्यां शुभजितौ स्वामिनः क्रियमाणः तिरुकल्याण महोत्सव कर्मणि ओम वृद्धिं भवन्तो प्रवन्तु कर्मणि ओम वृद्धिं भवन्तो प्रवन्तु कर्मणि ओम वृद्धिं भवन्तो प्रवन्तु समृद्धिः पुण्याः सर्वसमृद्धिः भजन्त्रीलु ओम आपोहिष्टामयो भवस्तानवोर्जे दधातन महेरणाय चक्षसे शिवतमोरथस्तस्य भाजयते हनः उशतेरिव मातरः मा अरङ्गमामभो यस्य क्षया इजन्वधा आपोषयधाजनः हिरण्यवर्णा सुजयप्पाभकाया सुजातकस्य पोयास्यन्द्रः अग्नियागर्भन्धरे विरूपास्तान आपश्यद्दुष्यो न भवन्तो सागो राजा वरुणो याति मध्ये सत्यानृते जनानां सुतयोजाः पावकास्तान आपश्यग्रस्यो न भवन्तो देवादिविकुर्वन्ति भक्षं यान्तरिक्षे बहुधा भवन्ति पृथिवीं पयशोऽन्वन्ति शुक्रास्तान आपश्यग्रस्यो न भवन्तो चक्षुषा पश्यदा पश्यवया तनुवोपस्पृशतत्वचं मे सर्वागुं अग्निगुं लब्धतो हेवो वयवर्त्यो बलमोजो निधत्ता सम्प्रयतीरहावनदपाहते स्नादानद्यो नामस्तता वो नामानि सिन्धवः प्रेषिता वरुणेन तास्ये भगुं समवर्गता नो इन्द्रो वो यतेस्तस्मादापो अनुस्तना कामग्स्कन्दमाना अमीवरत वोहिकम् इन्द्रो वशक्तिभिर्देवीस्तस्माद्वार्नाम वोहिको लोके देवाप्यस्कन्दमाना यथावशं पुराणि शर्महेरिति तस्मादुदकमुच्ये आपो भद्रा घृतमिदापासुरग्नि सोमो बिभ्रत्यापयित्ता रसामदभुजामरङ्गमामा प्राणेन सह वर्त्यसागन्नादपश्यामघोषो गच्छति मन्ये भेदानो अमृतस्रहिरण्यवर्णा अतमयदावः आपोहिष्टामयो भवस्तानऊर्जे दधातना हेरणायक्षसे श्रोतमारथस्तस्य भाजयते मातरः अरङ्गमामवो यस्कक्षया यजन्मथा आपोषयधाजनः विश्व आयवः जातवेदः पवित्रवत् शुक्रेण देवदीद्यते यत्ते पवित्रमर्चिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे देव सवितः पवित्रेण सवेन च ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् वेदपृष्ठामदन्तस्य धनाद्येषु वैश्वानरो रश्मिभिर्मा पुनातो प्राणेन शिरोमयो भो पृथिवी पयसा पयोभिः यज्ञे मा पुनीता सवितस्तुभिः हरिस्थैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनोपो दिव्यङ्कषः दिव्येन ब्रह्मणा ब्रह्म पुनीमहे पावमानीरध्येति संभृतगुणरसम् सर्वगुणभूतमस्नाति पावमानीर्यो अध्येति संभृतगुणरसम् सरस्वती दुहिरगुं सर्पिर्मधुदकम् पावमानी स्वश्चयनी भावयस्वती संभृतोरसा ब्राह्मणे स्वमृतगुं हितम् पावमानीर्दिशन्तुनः लोकमतो अमौ कामान् समर्थयन्तुनः देवीर्देवैः समाभृता पावमानी स्वश्चयनी घृतश्च्युतः ब्राह्मणे स्वमृतगो हितम् येन देवा पवित्रेण आत्मानं पुनते सदा पावमान्यः पुनन्तु राजावत्यं पवित्रम् हृदोऽध्यामकं हिरण्मयो ब्रह्मविदो वयो भूतं ब्रह्म पुनीमहे समीक्षा प्रवृणा विपुनातुमा जातवेदामोर्जयं दोषि विश्वकृद्विषेभ्यस्तेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः दक्षिणाकालः उदात्तरिमण्डैवाप्युस्नेहः सर्वाधिकः सर्वदत्तेषु सर्वाः शक्या एको लोकान् गर्भवत्पातु सर्वान् ज्ञानागुं होताश्वेषाग्तः
प्रथमेऽश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां प्रतिगृह्णातु सोमाय वासः रुद्रायाश्वं प्रजापतये पुरुषो कल्पं वश्वेजा पूष्णेमिं निर्वृत्य अस्वदरगर्धवो अस्तिनं गन्धर्वाप्सराभ्यस्रगलङ्करणे विश्वेभ्यो देवेभ्यो धान्यं वाचेन्नो समुद्रायापः दानस्यायाङ्गीरसाय वैश्वानराय रथम् वैश्वानर प्रत्नधाना कमारुहतु पृष्ठं बन्धमानः सुमन्मभे पूर्ववज्जनयज्जन्त भेदनौ समानमच्मा परियाति जागृभिः वरुणो नयतु देवि दक्षिणेऽग्नये वैश्वानराय रथम् तेनामृतत्वमस्य वयोधात्रे वयोमध्यमस्तु प्रतिगृहीत्रे कामाय कामः प्रतिगृहीता कामेन त्वा प्रतिगृह्णामि एषा ते कामदक्षिणा प्रतिगृह्णातु कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् मङ्गलाद्रिनिवासाय तुङ्गमङ्गलदायिने राज्यलक्ष्मी समेताय नारसिंहाय मङ्गलम् प्रह्लादवरद गोविन्द गोविन्द मातानुसिंहश्च पितानुसिंहः भ्रातानुसिंहश्च सखानुसिंहः विद्यानुसिंहो द्रविणं नुसिंहः स्वामी नुसिंहः सकलं नुसिंहः सिंहविभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय कृष्णाग्निभुजङ्गरोगक्लेशव्ययाय हरये गुरवे नमस्ते। नारसिंहां जय नारसिंहां जय नारसिंह యుగ యుగాల నాటి వీరసింహం లోక కంటకుల్ని సంహరించగలిగిన ఉగ్ర సింహం భక్తకోటి పైన కరుణ సుధలు చిలికించే కరుణ సింహం శ్వేత సింహం ఈనాడు లక్ష్మీ నారసింహునిగా కళ్యాణ నారసింహునిగా మా అందరి ముందు ఉన్నటువంటి పానక లక్ష్మీ నారసింహస్వామి వారి తిరు కళ్యాణం సంస్థలో కళ్యాణంగా ఈ మంగళగిరిలో సర్వమంగళయ సాన్నిధ్యంలో జరుగుతున్నటువంటి ఈ మహోత్సవంలో సమస్త జనులు స్వామివారి కళ్యాణ మహోత్సవాన్ని కళ్యాణ కమనీయ మూర్తిని సకల లోక విజయ స్ఫూర్తిని దర్శించడానికి ఉవ్విళ్ళూరుతున్న ఫాల్గుణ మాసం. సంవత్సరంలో ఫాల్గుణ మాసం వచ్చింది అంటే ఆ ఫాల్గుణ మాసం పౌర్ణమి ముందు రోజున స్వామివారి కళ్యాణాన్ని తనివి తీరా దర్శించాలని కుతూహలపడుతూ ఉంటుంది భక్తకోటి. అటువంటి మధుర క్షణాలు ఇవి. ఇటువంటి స్వామివారి యొక్క మంగళగిరి లక్ష్మీ నరసింహ స్వామివారి తిరుకల్యాణ మహోత్సవ క్షణాలు ఇవి. భక్తులారా, ఇటువంటి మహనీయమైనటువంటి సమస్త భక్త కోటి లక్ష్మీ నరసింహస్వామిని అత్యద్భుతమైనటువంటి వేదిక పైన, కళ్యాణ వేదిక పైన మణిమయ మండపంలో లోకాతీతమైనటువంటి లోక కమనీయమైనటువంటి వేదిక పైన దర్శించుకుంటూ ఆనందిస్తూ ఉన్నారు. ఈ కళ్యాణ మహోత్సవంలో